बहुशोभनं धन्यवादाः। इदानीम् अहम् अस्माकं महाविद्यालयस्य प्राचार्यमहोदयः स्वागतभाषणं दातुम् इति प्रार्थये। सुप्रभातम। नमो नमः। आज हम लोग चरक जयंती और संस्कृत डे को सेलिब्रेट कर रहे हैं और आज का पूरा प्रोग्राम फर्स्ट ईयर के जो बच्चे हैं वो कंडक्ट करेंगे, वो परफॉर्म करेंगे। पूरा संस्कृतमय वातावरण आज रहने वाला और साथ में संस्कृत के विद्वान सर संस्कृत में कुछ अपना उद्बोधन देंगे, संस्कृत के वैशिष्ट पर थोड़ा सा प्रकाश डालेंगे और उससे हम लोग सभी अभिभूत होंगे। संस्कृत का प्रचलन और संस्कृत की इम्पोर्टेंस सर डिटेल में बताने वाले हैं, लेकिन संस्कृत जो है वो देवों की वाणी बोली गई है, देव भाषा है और इस भाषा से हम ऑटोमेटिकली कनेक्ट होते हैं। हम लोग किस तरह से अपने आप को एक्सप्रेशंस कर सकते हैं, कितने टाइप से कर सकते हैं, कौन से शब्द का किस तरह से यूज करके पूरे अर्थ को हम लोग चेंज कर सकते हैं या मिनिमम वर्ड्स यूज करके हम लोग सही तरीके से अपने भावार्थ को पहुंचा सकते हैं। ये ताकत केवल पूरे विश्व में संस्कृत लैंग्वेज की। और सब भाषाओं की आप देखेंगे कि बहुत सारी लिमिटेशंस हैं, वो लिमिटेशंस संस्कृत में नहीं है। संस्कृत की जो व्याकरण है सबसे समृद्ध व्याकरण में से, और आप सब लोग जानते हैं कंप्यूटर की बेसिक जो लैंग्वेज को आइडेंटिफाई किया उसमें संस्कृत का चयन हुआ। तो ये बहुत सारी चीज़ें जो संस्कृत डे पे हम लोग बीइंग इंडियन इस संस्कृत भाषा को कैसे हम लोग प्रचार कर सकते हैं, कैसे उसको हम लोग डे टू डे की लाइफ में इन्वॉल्व कर सकते हैं। और आज के जो बच्चे हैं, जो मोस्ट ऑफ जो बच्चे गवर्नमेंट स्कूल से इंग्लिश मीडियम से हैं, वो सब बच्चे आज संस्कृत में संभाषण करेंगे, पूरा प्रोग्राम कंडक्ट करेंगे। तो ये हमारे टीचर को साधुवाद दूंगा कि उन्होंने जितनी मेहनत करके बच्चों को प्रिपेयर किया, तैयार किया है। तो इट्स रियली आई अप्रिशिएट ऑल द टीचर्स। साथ में बच्चों का भी मैं अप्रिशिएशन करूंगा कि उन्होंने जिस एंथुसियाज्म तरीके से इसकी प्रिपरेशंस की है और आई थिंक 50% क्लास इस पूरे प्रोग्राम में इन्वॉल्व है। तो आप देख सकते हैं कितने बच्चे जो है और संस्कृत के बारे में बहुत सारे अलग अलग स्तर पे अलग अलग वो प्रोग्राम करेंगे और कुछ नई चीज़ें शायद आपको देखने को मिलेगी। तो मैं भी बेसब्री से इस पूरे प्रोग्राम का इंतजार करूँगा और हम सब बैठ करके एंजॉय करते हैं। धन्यवाद। धन्यवाद महोदय। अधुना मुख्यातिथेः डॉक्टर राकेश सोमानी, डीन ऑफ स्कूल ऑफ फार्मसी, स्वागतार्थम् अस्माकं महाविद्यालयस्य प्राचार्य महोदयान् प्रार्थयामि यत् तैः मुख्यातिथेः पुष्पगुच्छद्वारेण स्वागतं कारयेत्। नमस्कार, नमो नमः। नमो नमः। आज के इस संस्कृत दिवस के अवसर पर मुझे यहाँ पे बोलने का मौका दिया है सर ने और पूरी टीम ने, इसके लिए मैं धन्यवाद ज्ञापित करता हूँ। सर ने तो संस्कृत के बारे में तो कहा ही है, नो डाउट ये देववाणी है और मुझे लगता है कि ये देववाणी से ज़्यादा एक पूरे समस्त सृष्टि की एक आधारशिला है। बेसिक केवल भाषा ही नहीं, एक कल्चर है, संस्कृति है। और आज मैं ये देख के बहुत मुझे अच्छा भी लग रहा है। सर मैं कहना चाहूँगा, बहुत बार हम नए पीढ़ी के बारे में थोड़े से टीचर्स जो होते हैं थोड़े से रुष्ट होते हैं कि सोशल मीडिया पे दिन भर रहते हैं, ये करते वो करते वगैरह वगैरह, दैट्स अ फैक्ट। बट आज ये जो वातावरण मैं देख रहा हूँ, मुझे लगता है कि मेरे जो विचार है वो थोड़े से मुझे बदलने पड़ेंगे, थोड़ा पॉजिटिव रहना पड़ेगा। कि मुझे लगता है कि आप जो लोग हैं ये भारत का भविष्य है। और आप देखिए
कि 2047 तक हम सबको भारत को विश्व गुरु बनाना है और विश्व गुरु की प्रमुख भूमिका रहेगी अगर हम हमारे कल्चर से, हमारे संस्कृति से, हमारे पूरा जो हमारा परिवेश है 5000 सालों का, उससे जुड़े रहेंगे। मुझे लगता है आज का ये जो आयोजन है उसी का एक भाग है। काफ़ी रियली अनफॉर्चुनेट कि हमें संस्कृत बोल नहीं पाते हैं, काफ़ी हद तक समझ नहीं पाते हैं, लेकिन निश्चित है कि ऐसा जो आयोजन हो रहा है, दिस काइंड ऑफ ऑर्गेनाइजेशन will always help us to boost our morals and to learn more into this context. I am really thankful to each one of you for being part of this and look forward to enjoy some of the events here. Thank you so much and my best wishes. धन्यवादः महोदयः। अधुना वयं प्रार्थनया सह कार्यक्रमस्य आरम्भं कुर्मः। तस्य निमित्तम् अहं लोकेशाम् आमन्त्रयितुम् इच्छामि। कृपया हस्तौ संयोजयतु। श्री
नारायण अत्र किं प्रचलति? कृपया वदतु। अद्य संस्कृत दिनाचरणमस्ति। उत्तमं, ततः अहम् आतिथ्यं करिष्यामि। शरद्वयं पार्श्व आगच्छ। एकः निमिषः प्रतीक्षा करोतु। अस्तु। यदि भवान् सूत्रधारणं करोतु तर्हि आवां किं करिष्यावः? न, भवन्तः अधिकं महत्त्वपूर्णं कार्यमस्ति। नारायण नारायण, किं कार्यम्? भवान् ब्रह्मदेवम् आमन्त्रणं करोतु। अवश्यं, किमर्थं न? नारायण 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 नारायण। सुस्वागतं ब्रह्मदेवाय। नमो नमः ब्रह्मदेवाय। इदातं भगवान् ब्रह्मदेवाय आगतः। कार्यक्रमस्य आरम्भं कुर्मः। अधुना अस्माकं पुरतः संस्कृतभाषायाः माधुर्यं नर्तक्यः प्रस्तुतं करोति। मधुर मनोहरामृततुल्य भाषा संस्कृतं। देवभाषा संस्कृतं, वेदभाषा संस्कृतं। भेदभावविनाशकं खलु दिव्य भाषा संस्कृतम्। उत्तमं, सुसम्यक्। अतः संस्कृतभाषायाः
विषयाः अधिकं ज्ञातुम् अहं जोयलां भाषणाय याचे। सर्वेभ्यः नमः। मम नाम जोयल मेहता अस्ति। अद्य अहं संस्कृतभाषायाः महत्त्वे विषये किञ्चित् वचनं वदामि। प्रश्नः एषः भवति, किं कारणं संस्कृतं पठामः? मम मित्राणि अवदत्, अरे संस्कृतं तु मातृभाषा, का आवश्यकता? अन्यतम् अवदत्, एतत् तु भाषा न अस्ति, परीक्षायाः पीडा अस्ति। किन्तु सत्यम् एतत् नास्ति। संस्कृतं न केवलं मातृभाषा अपि तु अमृतभाषा अस्ति। यत् एषा भाषा एव या वेदेषु रामायणे महाभारते च अस्ति, या योगस्य, नाट्यशास्त्रस्य, गणितस्य मूलम् अस्ति, या आयुर्वेदस्य, नीतिशास्त्रस्य च आद्यरूपम्। यदि भवतः मोबाइल द्वारा गूगल असिस्टेंट वा चैट जीपीटी उपयोगः क्रियते तर्हि जानन्तु, संस्कृत एव तदृशभाषा यः अति स्पष्टः नियमितः च अस्ति। यदि एषा भाषा कंप्यूटराय दीयते, सः मशीन् अपि ब्रह्मचारीव स्पष्टकार्यं करोति। एकदा मम पितामहः अवदत्, वत्स, यदि तव शब्दाः संस्कृतभाषायां सन्ति तर्हि तव वाक्यम् अस्ति यज्ञः। अहं पृष्टवान्, किन्तु संस्कृतभाषा उद्गम कथम् अभवत्? पितामहः प्रत्यवदत्, नटराजः शिव चिदम्बरनामनगरे आनन्दताण्डवम् अकरोत्। तस्य डमरुवादनस्य निनाद अद्भुतम् अक्षर ध्वनि प्रसूतः। शिवः 14 डमरूनि अहनत्। दिव्यध्वन्यः उत्पन्नः। एते ध्वन्यः एव पाणिनिना सङ्गृहीता माहेश्वरसूत्राणि इति प्रसिद्धाः। यत् संस्कृतं न केवलं भाषा किन्तु संस्कार अस्ति। सर्वत्र अस्मिन् भाषायां शान्ति, सौम्यता, साहित्यरस च दृश्यते। यदा त्वमेव माता च पिता त्वमेव श्लोकं पठामः तदा हृदयं भावनापूर्णं भवति। यदा सर्वे भवन्तु सुखिनः इति उक्ति पठ्यते तदा तु सर्वस्य कल्याणस्य कामना प्रकट्यते। वर्तमानकाले संस्कृतस्य उपयोग मित्राणि, एषा भाषा केवलं ग्रन्थेषु न तिष्ठति। भारतस्य सहस्रविद्यालयेषु संस्कृतं मुख्यभाषा अस्ति। जगति किञ्चित् ग्रामः अपि तु सर्वकार्याणि संस्कृतभाषा एव कुर्वन्ति। अतः एव संस्कृतं न पास्ट भाषा किन्तु प्रेजेंट परफेक्ट भाषा अस्ति। युवाः यदि संस्कृतं पठन्ति तर्हि न केवलं पाण्डित्य अपि तु बुद्धिः च विकसयते। नूतन युवतीभ्यः सन्देशः, यः छात्रा यूट्यूब वा इंस्टाग्राम रील्स दृष्ट्वा समयं नश्यन्ति, यदि तौ आधे समये संस्कृतं पाठः क्रियते तर्हि ते काव्यकारा वा श्लोकगायकाः अपि स्युः। अतः मित्राणि, एषा न केवलं भाषा किन्तु अस्माकम् आत्मा अस्ति। संस्कृतस्य माधुर्य, स्पष्टता, पवित्रता च अन्यत्र न दृश्यते। तस्मात् संस्कृत दिवसे वयं संकल्प कुर्मः, संस्कृत जीवयाम, संस्कृत हास्याम, संस्कृत लोकम्याम। धन्यवाद। जयतु संस्कृतम्, जयतु भारतम्। उत्तमम् उत्तमम्। भवन्तः जानन्ति यत् संस्कृतभाषायाः रमणीयता विशेषा अस्ति। तव वचनम् अतीव सत्यम्। केवलम् एकेन वर्णेन अपि संस्कृतभाषायां श्रीकृष्णस्य, श्रीरामचन्द्रस्य अत्यन्तं सुन्दरं वर्णनं कृतमस्ति। किं तथापि अस्ति? आम्, अधुना अहं केयूरी इत्यस्याः अत्र आगमनं प्रार्थये। दाददो दुद्ध्य दुद्ध्यादि दादादो दुद्ध्यदीददो दुद्ध्यादं ददददै दुद्ध्यै ददादद ददौ ददः। किं भवन्तः अस्य श्लोकस्य अर्थं जानन्ति? आम, अहम जानामि। आम्, वदतु। तो इसका अर्थ ये है कि भगवान कृष्ण, जो कि खुद दान देने वालों को दान देते हैं और बुरा काम करने वाले लोगों को पीड़ा पहुंचाते हैं, उन्होंने एक शिशुपाल नाम के कष्ट देने वाले दुश्मन को
एक पीड़ादायक बाण दिया जो कि दान देने वाले और दान न देने वाले दोनों के शत्रुओं का नाश करते हैं। आम सम्यक्। भवन्ति अस्य श्लोकस्य अर्थमपि जानन्ति वा? काकौ के केक के काक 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 कुकाक काक कुकक। नो, अहम न जानामि। अस्तु, अहम कथयामि। श्लोक का मूल भाव यह है कि ब्रह्म, पृथ्वी, स्वर्ग और विभिन्न प्राणियों में एक ही आनंद व्याप्त है। यह आनंद मोर की आवाज एवं कौवे की आवाज और सभी लोगों में भी मौजूद है। इस श्लोक का अर्थ यह भी है कि भगवान राम जो स्वयं ब्रह्म है, पृथ्वी और स्वर्ग में मौजूद है, उनके भक्त जैसे कि काकभूषण भी वही आनंद प्राप्त करते हैं। इस प्रकार यह श्लोक भगवान राम की सर्वव्यापकता और आनंद की एकता का वर्णन करता है। धन्यवाद। भवत्याः अतिशयं सौम्या च सुज्ञा च। अनन्तरं किं भविष्यति? प्रहेलिकया वक्ष्यामि। अस्तु, वदतु। धर्मस्य मार्गे चलितं सदा, वनगमनं मम तपसा सदा। धर्मस्य मार्गे चलितं सदा, वनगमनं मम तपसा सदा। सीताहरणं दुःखदं मम, सीताहरणं दुःखदं मम, लङ्काविजयो जयः खलु मम। कः अहम्? ततः रामायणस्य प्रदर्शनं रमामहे। जब अधर्म अपने चरम पर था, तब धर्म की पुनर्स्थापना के लिए भगवान विष्णु ने श्री राम का अवतार लिया। रामायण न केवल भगवान राम की कथा है, बल्कि यह हर युग, हर जीवन और हर दिल में छिपे धर्म का प्रकाश है। आइए इस पावन कथा की यात्रा को शुरू करें। अयोध्या के राजा दशरथ के 4 दिव्य पुत्र थे। राम सबसे बड़े थे। राम का विवाह राजा जनक की पुत्री सीता से हुआ। राम को जब 14 वर्षों का वनवास मिला, तब लक्ष्मण और सीता भी उनके साथ गए थे। आदो राम तपोवनादिगमनम्। एक दिन रावण की बहन शूर्पणखा राम और लक्ष्मण के समक्ष विवाह का प्रस्ताव रखती है। उनके मना करने के पश्चात वे सीता पर आक्रमण करने की कोशिश करती है। लक्ष्मण उनकी नाक काट देते हैं। वे रोती हुई रावण के पास पहुंच जाती है। रावण मारीच द्वारा प्रतिशोध लेते हैं। मारीच एक स्वर्ण मृग का रूप धारण कर वन में आते हैं। सीता के कहने पर राम उन्हें पकड़ने जाते हैं। राम की आवाज में चिल्लाने से लक्ष्मण, सीता घबरा जाती है और लक्ष्मण को उनके पास भेज देती है। लक्ष्मण ने लक्ष्मण रेखा खींची ताकि सीता सुरक्षित रहे। हत्वा वृदं कांचनम्। रावण एक साधु के रूप में सीता का अपहरण करता है। वैदेही हरणम्। और पुष्पक विमान में बिठाकर ले जाता है। इसी दौरान एक वृद्ध पक्षीराज जटायु रावण को रोकने का प्रयास करता है, किंतु रावण उसे घायल कर देता है। बाद में जटायु द्वारा सीता के हरण की जानकारी मिलती है। जटायु मरणम्। वे सीता की खोज में ऋष्यमुख पर्वत पहुंचते हैं। वहां हनुमान राम और सुग्रीव की मित्रता कराते हैं। राम ने सुग्रीव से वादा किया कि वे उन्हें उनका राज्य अवश्य दिलवाएंगे। सुग्रीव संभाषणम्। बाली और सुग्रीव की लड़ाई के दौरान राम बाली का वध कर देते हैं।
बालिनिग्रहणम्। हनुमान को सीता की खोज के लिए भेजा गया। समुद्र तरणम। लंका पहुंचते ही हनुमान को अशोक वाटिका में सीता मिली। लंकापुरी दाहनम। उन्होंने श्री राम को खबर की। राम ने वानर सेना के साथ लंका पर चढ़ाई की, रावण का वध किया। पश्चात् रावण कुंभकर्ण हननम। और सीता को सम्मान पूर्वक वापस लाया गया। श्रीरामचंद्र कृपालु भज मन हरण भव भय दारुणम्। नव कंज लोचन कंज मुख कर कंज पद कंजारुणम्। गणित छवि नवनीत नीरद सुंदरम। पटपीत मानहु तड़ित रुचि शुचि नौमि जनक सुतावरम्। श्रीरामचंद्र कृपालु भज मन हरण भव भय दारुणम्। श्रीराम भज दीनबन्धु दिनेश नित्यवंशनिकन्दनम्। रघुनन्द आनन्द कंद कौशल चन्दन शरथ नन्दनम्। श्रीरामचन्द्र कृपालु भज मन हरण भव भय दारुणम्। श्रीराम सिर मुकुट कुंडल तिलक चारु उदार अंग विभूषणम्। आजानुभुज शरचाप धर संग्राम जितखर दूषणम्। श्रीराम इति वदति तुलसीदास शंकर शेष मुनिमनरञ्जनम्। मम हृदय कञ्ज निवास कुरु कामादि खलदर गञ्जनम्। श्रीरामचन्द्र कृपालु भज मन हरण भव भय दारुणम्। नव कंज लोचन कंज मुख
कञ्ज अति उत्तम अभिनयः। संगीतस्य मधुरिमा अद्भुतः। नारायण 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 सत्यं विजयं प्राप्नोत असत्यं पराजितम्। अरे भवान् किमर्थं नृत्यसि? इन्द्रलोके तस्मात् कारणात् अनेकाः अप्सराः सन्ति। अस्तु पश्यामि अहम्। जगज्जालपालं गजकण्ठमालं शरच्चन्द्रबालं महादैत्यकालं नमो नीलकायं दुरावारमायं सुपद्मासहायं भजेऽहं सदाम्बोधिवासं जलपुष्पहासं जगत्सन्निवासं शतादिव्यभासं गदाचक्रशस्त्रं लसत्पीतवस्त्रं हसच्चारुवक्त्रं भजेऽहं आत्मा रामानन्दरमण आत्मा रामानन्दरमण अच्युत केशव हरिनारायण अच्युत केशव हरिनारायण आत्मा रामानन्दरमण भवभयहरण वन्दितचरण भवभयहरण वन्दितचरण रघुकुलभूषण राजीवलोचन रघुकुलभूषण राजीवलोचन आदिनारायण आनन्दशयन आदिनारायण आनन्दशयन सच्चिदानन्दा सत्यनारायण सच्चिदानन्दा सत्यनारायण आत्मा राम आत्मा राम आत्मा रामानन्दरमण अच्युत केशव हरिनारायण अच्युत केशव हरिनारायण कौतुकजनक नृत्यम्। नारायण नारायण सर्वथा प्रशंसनीयम्। संस्कृत भाषायां गीतानि अतीव अर्थपूर्णानि सन्ति। न केवलं गीतम् अपि तु संस्कृत भाषा अतीव रुचिरा अस्ति। योग्यम्। अतः इति विषयं वक्तुम् अहं वंशिकायाम् आह्वयामि। संस्कृत भाषायाः महत्त्वम्। संस्कृत भाषा अस्माकं देशस्य प्राचीनतमा भाषा अस्ति। प्राचीनकाले सर्वे एव भारतीयाः संस्कृत भाषा एव व्यवहारं कुर्वन्ति स्म। कालान्तरे विविधाः प्रान्तीयाः भाषाः प्रचलिताः अभवन्, किन्तु संस्कृतस्य महत्त्वम् अद्यापि अक्षुण्णं वर्तते। सर्वे प्राचीनग्रन्थाः चत्वारो वेदाश्च संस्कृत भाषायाम् एव सन्ति। संस्कृत भारत राष्ट्रस्य एकतायाः आधारः अस्ति। संस्कृत भाषायाः यत् स्वरूपम् अद्य प्राप्यते तदेव अद्यतः सहस्रवर्षपूर्वम् अपि आसीत्।
अस्य व्याकरणं पूर्णतः तर्कसम्मतं सुनिश्चितं च अस्ति। आचार्य दण्डिना सम्यगेवोक्तं। भाषासु मुख्या मधुरा दिव्या गीर्वाण भारती। अधुना अपि संकटस्य कृते संस्कृत भाषा अतीव उपयुक्ता अस्ति। भारतीय गौरवस्य रक्षणाय एतस्याः प्रसारः सर्वैरेव कर्तव्यः। अतः एव उच्यते संस्कृतिः संस्कृताश्रिता। धन्यवादः। भवत्याः प्रतिभा अद्वितीया। अरे, एषः कः शब्दः अस्ति? कश्चित् अष्टलक्ष्मीदेव्याः उपासनां करोति इव दर्शयति। चलाम, वयमपि पश्याम। अस्तु।
अद्भुतम्। इन्द्रलोक्यापि संस्कृतभाषायाः एषः उपयोगः दिव्य प्रतिभाति। परन्तु ब्रह्मदेवेन संस्कृतभाषायां यत् आयुर्वेदविज्ञानं पृथिव्यां प्रेक्षितं तस्य किं जातमिति पश्यामः। नारायण नारायण। बहुत बढ़िया आयुर्वेद होता है। We are entering into the classroom scene. The lecture starts at 9 a.m. Two students enter the scene. They are 20 minutes late. सुप्रभातं नमो नमः। नमो नमः सुप्रभातं। किं मां विलम्बं जातम्? आम् आवां 20 निमेषपर्यन्तं विलम्बिताः स्म। किम् अध्यापकः महाविद्यालये आगतः? आम् इदानीम् आवां किं कुर्वः? अस्तु तर्हि चायपानं कर्तुं गच्छामः। उत्तमम्। Now we move into the classroom where Professor Dr. Satyaraj is conducting the lecture. सुप्रभातं नमो नमः। सुप्रभातं कृपया उपविशन्तु। किमिदं कस्मात् कारणात् अद्य अनेके छात्राः उपस्थिताः? महोदयः अद्य अतिवृष्टिः भवति तस्मात्। कीदृशवृष्टिः? बहिः सूर्यातपः अस्ति। अस्तु उपस्थितिं पुस्तिकां पश्यामि। अनुक्रमाङ्क एकः सा सदैव अनुपस्थिता। अनुक्रमाङ्क 2 उपस्थिता। 3 उपस्थिता। 4 तन्वी उपस्थिता। तन्वी स्वस्वर कथं पुल्लिङ्गवत् श्रूयते? मौनं भव। कः अन्यस्य उपस्थितिं दर्शयति? किमिदं विनोदः? किमर्थं सर्वे अत्र आगतवन्तः? जानामि जानामि। आम् वदतु। वयं भिक्षुका भवितुम् अत्र समागताः। अरे मूढ, वयं तु भक्षका भविष्यामः, न भिक्षुकाय आगतः। न वयं भिषकः भवितुम् अत्र आगताः। उत्तमम् उत्तमम्। भिक्षुका भवतु भक्षका भवतु। क्षमस्व मे महोदय, क्षमस्व मे। इति आगामि न करोमि। एवमेव इदं किञ्चित् अपि गम्भीरं नास्ति। अद्यतनं व्याख्यानम् अहं करिष्यामि। शिंदे सर निघाले क्लास सोडून. ब्रह्मदेवाय येन उद्देशात् भवान् आयुर्वेदज्ञानं पृथ्व्यां प्रेषितवान् स उद्देशः पूर्णतः सफलः न जातः। न एषा परिस्थिति नास्ति। आयुर्वेदस्य च सदुपयोग अपि भूयते। पश्यतु। In the chaos of modern life, where deadlines scream louder than dreams and meetings replace meals, many forget their roots, their health, and their purpose. Amongst them was Tanushree, a strong, ambitious woman in the high-rise towers of the corporate world. But while chasing success, she lost herself. Her life became a blur of emails, late nights, and pressure. She ignored the quiet warnings, sleepless nights, tired eyes, skipped meals, until the pain could no longer be ignored. Tanushree's body finally gave in. She woke up not to a fresh morning, but to a hospital room, blinking monitors and harsh realities. We now move on to the hospital room where Tanushree is being consulted by Dr. Nupur.
अधुना स्वस्था अस्मि, किन्तु मां किमभवत्? भवत्या हृदयविकार आसीत्, तर्हि एषः समय सुरक्षित जातः, किन्तु यदि पुनः दिनचर्यां न परिवर्तन करोषि तर्हि अग्रे स्वस्थ भविष्यसि इति कथयितुं न शक्यते। परन्तु मां कार्यालये अतीव कार्याणि सन्ति, तथा च मासान्ते एका महत्त्वपूर्णा संगोष्ठी अपि अस्ति। यदि जीवनस्य प्रतिस्नेहः अस्ति चेत् अधुना एव जीवनशैली परिवर्तन करोतु। अस्तु। Sometimes it takes a breakdown to spark a breakthrough. Tanushri's world was shattered, not by failure, but by her own body's plea for care. Just when she hit rock bottom, life sent her a friend. तनुश्री, अधुना तव स्वास्थ्यं कथमस्ति? न जानामि, मम चित्तम् अत्यन्तभ्रमितम् अस्ति। अहं चिन्तयामि यत् त्वा विश्रान्ति अपेक्षसे। अस्तु, तर्हि कुत्र गच्छेयम्? मम ग्रामं गच्छाव। तत्र पर्यावरणं शुद्धं तथा शान्तं च अस्ति। अस्तु, चलावः। Far from the city's mayhem, in the lap of nature, healing often begins. As Tanushri stepped into the countryside, she didn't just breathe fresh air, she unknowingly stepped closer to her roots. ग्रामं कथमस्ति? एतद् ग्रामं सुन्दरः अस्ति। ग्राम्यजीवनं तु अतीव सुन्दरमस्ति। शृणु, एषः जनसमूहः किमर्थं तत्र तिष्ठति? एषः वैद्यायैः तन्वयैः रुग्णालयः। सा इह 20 वर्षपूर्वं चिकित्सां करोति। पश्य, एकः रुग्णः प्रसन्नेन बहिरागच्छति अतीव। तिष्ठ तिष्ठ, भवत्याः हर्षस्य कारणं किम्? अहम् इतः पूर्वं क्षयरोगात् अतीव ग्रस्ता अस्ति। वारंवार कासेन पीडित, आधुनिक चिकित्साय औषधसेवनात् अनन्तरं मम स्थितिः दूषिता जाता, किन्तु वैद्यातन्वी आयुर्वेद चिकित्सा अहं स्वस्थ जातः। अति उत्तमं, श्रुत्वा सन्तोष जातः। Tanushri was deeply moved by the stories of healing, of people restored not by machines but by ancient wisdom. Something stirred within her, with curiosity perhaps or hope, and so she went to meet Vaidya Tanvi. She shared her problems and her condition. Vaidya Tanvi prescribed various regimens along with some herbal medicine and a valuable lifestyle. These were meant to help her change or prevent the imbalance in her way of life. She asked her to revisit after a month. One month passed in the tranquility of village life. With herbs, rest and peace, Tanushri began to bloom again. A transformation was taking place, not only in her body, but deep within her soul. Now it was time to meet Vaidya Tanvi again. Namaste Vaidya. कथमसि तनुश्री? मम स्वास्थ्ये महान् परिवर्तनः दृश्यते। सम्यक्। महोदया, एतादृशी आयुर्वेदशास्त्रे किं वैशिष्ट्यं यत् आधुनिकचिकित्सायां न वर्तते? एषः आयुर्वेदस्य रहस्यं यत् ब्रह्मणः आशीषः च अस्ति। ब्रह्मणा सह आयुर्वेदस्य का सम्बन्धः? आयुर्वेदः प्रथमं ब्रह्मणः एव उपदिष्टः। एतत् न तु केवलं चिकित्सायाः शास्त्रम् अस्ति, अपि तु देव ऋषिमुनीनां प्रदत्तज्ञानम्। अस्तु, अहम् आयुर्वेदस्य अवतरणं भूमौ कथम् आयातः इति ज्ञातुं शक्नोमि? किं भवती द्रष्टुम् इच्छति? आम्। आचक्षुषि निमील्य ओम इति जपतु। ब्रह्मा स्मृत्वायुषो वेदं प्रजापतिं मजीग्रह सोऽश्विनो तो सहस्राक्षम् सो त्रिपुत्राय
मुनी ते अग्निवेशादिकांस्ते तु पृथक् तन्त्राणि ते What is Ayurveda? More than medicine, it is a bestowal of sacred wisdom passed down through generations. As her eyes closed, a vision unfolded. She witnessed something divine. She saw how Ayurveda descended from Lord Brahma. She visualized the recount of Ayurveda, the science of life, health, and harmony. आयुर्वेदस्य वास्तवं सुन्दरः अस्ति, परन्तु यदि सम्यक् अध्ययनं कुर्यात् तर्हि एवम् उत्तमः वैद्यः भवितुं शक्यते। किन्तु एतेषां बालकानां तान् विषये कः वदिष्यति? तिष्ठतु, अहं तेषां कृते तद् व्याख्येयम्। मया मनुष्यसृष्टे पूर्वम् आयुर्वेदः सृष्टः। सः केवलं चिकित्साविज्ञानं नास्ति, अपि तु जीवनस्य शास्त्रमस्ति। आयुर्वेदः आहारं, चिन्तनं, निद्राम्, आचरणं च सम्यक् प्रकारेण शिक्षयति। सः केवलं रोगनाशं न करोति, रोगप्रतिबन्धम् अपि करोति। प्रत्येकस्य जीवनस्य स्वरूपं विशेषमस्ति। आयुर्वेदः तस्मिन् हि आधारं स्थापयति। तस्य पालनं कुर्वन् जीवः दीर्घजीवी, स्वस्थ, सुखं च भवति। स्वस्थयमेव धर्मस्य, अर्थस्य, कामस्य, मोक्षस्य च मूलं। स्वस्थं विना जीवनं निस्सारम्। अतः सर्वे जनाः अस्य दिव्यविज्ञानस्य सम्मानं कुर्वन्तु। आयुर्वेदः जीवनरक्षाय, आत्मोन्नत्यै च मम दिव्यज्ञानमस्ति। आम्, योग्यम्। धन्यवादः। सम्प्रति प्रमुख वक्तृत्वरूपेण समायताः श्रीमान् विक्रांत जोशी महागाः अत्र उपस्थिताः। तर्हि तेषां पुष्पगुच्छद्वारेण सम्मानं कर्तुं इत्यर्थः डॉक्टर राकेश सोमानी महोदयान् प्रार्थयामि यत् तैः सम्मानं कारयेत्। हिमालयकिरीटिनी ब्रह्मराजर्षिरत्नाढ्यां वन्दे भारतमातरम्। पठामि संस्कृतं नित्यं, वदामि संस्कृतं सदा, ध्यायामि संस्कृतं सम्यक्, वन्दे संस्कृतमातरम्।
संस्कृतस्य प्रसाराय नैजं सर्वं ददाम्यहं संस्कृतस्य सदा भक्तो वन्दे संस्कृतमातरम् संस्कृतस्य कृते जीवन् संस्कृतस्य कृते यजन् आत्मानमाहुतं मन्ये वन्दे संस्कृतमातरम् वन्दे संस्कृतमातरम्। सर्वेभ्यो सादरं प्रणामः। अत्र उपस्थिताः मान्यवराः, विद्यालयस्य प्राध्यापकाः तथा च विभागप्रमुखाः, सर्वेभ्यः सादरं प्रणम्य मम मनोगतं किञ्चित् वदामि। अत्र व्याख्यानमिति बहु किमपि न चिन्तयन्तु। अहं न आयुर्वेदछात्रः, अहं तु संस्कृतप्रेमी अस्मि, संस्कृतभक्तः अस्मि। अतः संस्कृतभाषाविषये मम विचारान् प्रस्तुतीकरोमि। अहं तु सरलं संस्कृतं जानामि, तर्हि सरलसंस्कृतेन एव वदामि। सर्वप्रथमम् अत्र सांस्कृतिककार्यक्रमाणां सादरीकरणं ये कृतवन्तः तेभ्यः सर्वेभ्यः आयुर्वेदछात्रेभ्यः धन्यवादान् व्याहरामि। नाम अत्र इन्द्रपुरीम् आगत्य स्वर्गसुखं प्राप्तमिति मन्ये। पुनः अत्र स्वर्गे वायुः अपि शीतः अस्ति एव। शीतः अभवत्। पृथिव्यां तथा अनुभवः नास्ति खलु। पृथिव्यां सर्वत्र उष्णता भवति, विशेषतः भारते। अस्माकं शीत ऋतुः तु नास्ति एव, ग्रीष्म ऋतुः, वर्षा ऋतुः। तर्हि इन्द्रपुरीम् आगत्य किञ्चित् शैत्यम्, अतः अहं राङ्कवं धरामि, कृत्वा एव वदामि। अस्तु, तर्हि अत्र मया सूचितं यत् प्रथमवर्षस्य तथा च द्वितीयवर्षस्य अपि छात्राः अत्र उपस्थिताः सन्ति आयुर्वेदस्य। तर्हि कथं भवति संस्कृतभाषायाः अस्माकं परिचयः भिन्नभिन्नमार्गैः भवति। विशेषतः भारते चिन्तयामः चेत् बाल्यकालतः न ततः पूर्वं कदाचित् यदा वयं मातुः उदरे स्मः तदा आरभ्य अस्माकं संस्कृत भाषायाः परिचयः भवति। तस्य कारणं संस्काराः, गर्भाधानम् इति ततः आरभ्य संस्काराणाम् आरम्भः भवति। ये च सर्वे संस्काराः संस्कृते सन्ति। अतः वयं सुपरिचिताः संस्कृतेन। एकं तु संस्कारमाध्यमेन तद् गर्भाधानतः अन्त्येष्टिपर्यन्तम् इति एकं। पुनः बाल्यकाले अस्माकं मातापितरौ अथवा पितामहः पितामही, मातामहः मातामही, ते अपि अस्मान् प्रारम्भिकश्लोकान् पाठयन्ति। अस्माकं दिनस्य आरम्भः एव कराग्रे वसते लक्ष्मीः करमध्ये सरस्वती एवं भवति। पुनः स्नानसमये गङ्गे च यमुने चैव गोदावरी सरस्वती। एवं विशिष्ट यः यत् अन्धितमस्ति अस्माकं नित्यकार्याणि तत्र संस्कृतं योजितं, सहजतया योजितमस्ति। भोजनमन्त्रः अपि भवति, ब्रह्मार्पणं ब्रह्महविः इति। सायङ्काले शुभं करोति कल्याणं किञ्चित् योजयामि अत्र। शुभं करोति कल्याणम् इति केवलं सायङ्काले वक्तव्यः मन्त्रः नास्ति, कदापि शक्यते। सर्वेषां कदाचित् भ्रमः भवति। सायङ्काले यदा दीपः ज्वलति अथवा ज्वाल्यते तदा एव शुभं करोति, न, तत्र तथा उल्लेखः नास्ति। भवतु, तर्हि दीपप्रज्वालनसमये पुनः रात्रौ निद्रायाः पूर्वमपि रामं स्कन्दं हनुमन्तं वैनतेयं वृकोदरं शयेन यः स्मरेन् नित्यं दुःस्वप्नस्तस्य नश्यति। एवम् अस्माकं दिनचरी संस्कृतेन परिपूर्णा अस्ति। भारतीयानाम् अस्माकं रक्ते संस्कृतम् अस्ति एव, केवलं तद् बहिः निष्कासनीयं, तत् कार्यं भवति। तर्हि केन माध्यमेन? एकं तु अहम् इदानीं यानि उदाहरणानि उक्तवान्
तानि सर्वाणि उदाहरणानि विशेषतः श्लोकाः मन्त्राः वा वेदमन्त्राः इत्युक्ते आध्यात्मिकं तदपि वस्तुतः न वक्तुं योग्यं, परं श्लोकमन्त्रमाध्यमेन एव संस्कृतभाषायाः परिचयः। अतः देवभाषा संस्कृतम् इत्येव अस्माकं सर्वेषां मनसि दृढं तिष्ठति। देवानां भाषा देवः जानीयात्, अहं किमर्थं वदामि एवं भवति कदाचित्। तर्हि न केवलं तथा, संस्कृते केवलं श्लोकमन्त्राः सन्ति इति न, अपि तु तत्र विज्ञानम् अपि अस्ति इति विषये अहं किञ्चित् भवतां सर्वेषां परीक्षां करोमि। तत्र पाइथागोरस् सर्वे जानन्ति, तर्हि कदाचित् कष्टम् इदानीं गणितम् इत्युक्ते पाइथागोरस् तत् यत् प्रमेयम् अस्ति, सिद्धान्तः अस्ति, ततः पूर्वं केन संशोधितः वा पूर्वम् उक्तः कोऽपि जानाति वा? अत्र पाइथागोरस् इति सः तु अनन्तरं कृतवान्, ततः बहुभ्यः वर्षेभ्यः पूर्वं प्रायशः सहस्रं कः तस्य अन्वेषणं कृतवान्? आर्यभट्टः। तत् आर्यभट्ट भास्कराचार्य इति वयं नामानि जानीमः अथवा वदामः? अस्तु, वदामि वा अहम्? अस्तु, बोधायन ऋषिः। बोधायन ऋषिः वस्तुतः अस्माकं सर्वे ऋषिमुनयः वैज्ञानिकाः एव। तर्हि बोधायन ऋषिः एतत् पाइथागोरस्तः पूर्वं कदाचित् 500 वर्षेभ्यः पूर्वम् उक्तवान्। तत् अहं दिनाङ्कम् इत्यादिकं न स्मरामि, परं बोधायन ऋषिः तत्र शुल्बसूत्रम् इति कश्चन भागः अस्ति, तत्र लिखितवान् अस्ति एतद् विषये, यत् पाइथागोरस् इदानीं वयं जानीमः तत्। अस्तु, अन्यत् पाय वैल्यू तद्विषये कः अन्विष्टवान्? इदानीं तदुत्तरम् अपेक्षितम्, आर्यभट्टः। सत्यं। तर्हि पाय इति यत् किं विशिष्टमस्ति तस्य संशोधनं तद्विषये आर्यभट्टः तस्य ग्रन्थे आर्यभटीयम् इति ग्रन्थे लिखितवान् अस्ति। पुनः सर्कम्फरेन्स् आफ् अर्थ इति पृथिव्याः परिघः, तद्विषये अपि तस्य ग्रन्थे उल्लेखः अस्ति। बीजगणितम्, अङ्कगणितम् एतद्विषये कः उक्तवान् जानन्ति वा? भास्कराचार्यः। गुरुत्वाकर्षणं वयं जानीमः, न्यूटन् बलं पतितं वृक्षात्, तेन कारणेन संशोधनं। परं ततः पूर्वम् अपि भास्कराचार्येण तस्य ग्रन्थे लीलावती ग्रन्थे उल्लेखः अस्ति गुरुत्वाकर्षणस्य विषये। एतत् सर्वं सप्रमाणं वदामि, उल्लेखः अस्ति। तर्हि संस्कृते एतादृशाः ग्रन्थाः भास्कराचार्यः, आर्यभट्टः, बोधायन ऋषिः, एते तु देव श्लोकमन्त्रग्रन्थाः न सन्ति। इतोपि एकम् उदाहरणं वदामि। तत्र विमानविषये कः विमानस्य आरम्भे तत्र उड्डायनं कृतवान् वा किं विमानस्य संशोधनं कृतवान्? कोऽपि जानाति वा? विमानविषये राइट ब्रदर्स। सत्यं, राइट ब्रदर्स इति वयं सर्वे जानीमः। परम् अस्माकं प्राचीनः महर्षिः किं नाम योग्यं, सः तस्य ग्रन्थस्य आधारेण कृतवान् पदे इति। परं ग्रन्थः कः? तर्हि अंशुबोधिनी भारद्वाज ऋषिः। महर्षिः भारद्वाजः एकं ग्रन्थं लिखितवान्, यन्त्रसर्वस्वम्। ग्रन्थस्य नाम अस्ति यन्त्रसर्वस्वम्। तस्मिन् ग्रन्थे एकं प्रकरणम् अस्ति, प्रकरणं चैप्टर् विमानतन्त्रम् इति। तत्र विमानस्य विषये एवं सविस्तरं लिखितम् अस्ति। इत्युक्ते विमानस्य भागाः के भवन्ति, तत्र कः धातुः उपयुज्यते, पुनः सूक्ष्मः विचारः वैमानिकस्य आहारः कथं भवेत् एतत् अपि तत्र सूचितमस्ति। एतावत् दीर्घं गभीरं चिन्तनं कृतमस्ति। यन्त्रसर्वस्वं, पुनः किमर्थं वदामि, गृहं गत्वा पश्यन्तु भवन्तः सर्वे। तर्हि भारद्वाज ऋषिः यन्त्रसर्वस्वम् इति ग्रन्थः। एवं बहूनि उदाहरणानि वक्तुं शक्नोमि। तत् पदार्थविज्ञानं
भौतिकशास्त्रं महर्षिः कणादः, रसायनशास्त्रं नागार्जुनः, रसायनसार इति ग्रन्थः अस्ति। मेटलर्जि धातुविषये तु भारतीया पद्धतिः या अस्ति इत्युक्ते जिङ्क् यत् अस्ति झडेन्, तस्य अतीव शुद्धं स्वरूपं कथं प्राप्तव्यम् एतद्विषये भारतीया पद्धतिः विशिष्टा। एवं बहूनि उदाहरणानि सन्ति। एतत् किमर्थम् उक्तवान्, संस्कृते विज्ञानम् अपि अस्ति, सैन्स् इन् संस्कृत। अस्माकं संस्कृतभारत्याः एका प्रदर्शिनी एक्सिबिशन् वर्तते, सैन्स् इन् संस्कृत, भवन्तः द्रष्टुं शक्नुवन्ति। तर्हि मम कथनस्य आशयः यत् इदानीम् आयुर्वेदमाध्यमेन अस्माकं प्रवेशः, उदाहरणार्थं चिन्तयन्तु, एकः पर्वतः अस्ति, पर्वतः तु किं वदामः, धातूनां खनिः, पर्वतः धनवान् इति, इत्युक्ते तत्र विविधानि खनिजानि भवन्ति, वनस्पतयः भवन्ति, औषधयः भवन्ति आयुर्वेददृष्ट्या अपि। तर्हि भण्डारः अस्ति, सङ्ग्रहः अस्ति, तत्र विविधसम्पत्तीनां सङ्ग्रहः नाम पर्वतः। तर्हि पर्वतं गन्तुं विविधाः मार्गाः भवन्ति, भवितुमर्हन्ति खलु। यथा रायगढ दुर्गः अस्ति, तर्हि भिन्नभिन्नमार्गैः गन्तुं शक्यते। तथा संस्कृतपर्वतः कश्चन, संस्कृते बहु किमपि, यथा पर्वते विविधाः सम्पत्तयः भवन्ति, तथा संस्कृत नाम्नि पर्वते बहु किमपि ज्ञानं विज्ञानम् अस्ति, बह्व्यः शाखाः सन्ति। तत्र एकस्मिन् मार्गे अस्माकं प्रवेशः आयुर्वेदमाध्यमेन। अतः अस्माभिः अन्यदपि सौन्दर्यम्, अन्ये अपि मार्गः द्रष्टव्यः अवश्यं। संस्कृते किम् अस्ति, न केवलम् आयुर्वेदः, अपि तु अन्याः शाखाः अपि तत्र भवन्ति एव। इदानीं कोरोनातः अनन्तरं तत्र योगशास्त्रम् आयुर्वेदः एतस्य बहु प्रसिद्धिः जाता अस्ति। अतः तत् केवलं मार्गद्वयं न, अपि तु भिन्नभिन्नप्रकारैः वयं तत्र संस्कृते विज्ञानं ज्ञातुं शक्नुमः। पुनः तत्र प्रत्येकं शाखायाः सम्बन्धः भवति। यथा योगशास्त्रमस्ति, आयुर्वेदः अस्ति, तर्हि आयुर्वेदचिकित्सा भवन्तः करिष्यन्ति, तत्र योगं योजयन्तु। कारणं शारीरिकं स्वास्थ्यं न केवलं खलु। किञ्चित् मध्ये विषयान्तरं करोमि। एकः एलोपथी वैद्यः, एकः आयुर्वेदवैद्यः, द्वयोः चर्चा। तर्हि कः भेदः चिकित्सायां? तर्हि सः उक्तवान् यत् यदा कोऽपि रुग्णः एलोपथी वैद्यं प्रति गच्छति, तर्हि सः किं पश्यति, तस्य हस्तौ, चरणौ, जिह्वा, नासिका, नाम बॉडी पार्ट्स्, अवयवान् पश्यति, अवयवचिकित्सां करोति, बॉडी रूपेण पश्यति केवलं। परम् आयुर्वेदवैद्यस्य समीपं यदा गच्छति रुग्णः, तर्हि तस्य आहारः कथमस्ति, तस्य आह्निकं दिनाचरणं कदा किं करोति, पुनः तस्य मनसः विषये अपि अधिकं किञ्चित् स्वस्थ एतस्य काचित् व्याख्या अपि अस्ति खलु। अहं न सम्यक् स्मरामि, चरकसंहितायां कुत्रचित् यत् समदोषः समाग्निश्च समधातु नगरप्रियः। द्वितीयपङ्क्ति, प्रसन्नात्मेन्द्रियः, प्रसन्नः आत्मा इन्द्रियाणि यस्य सः। तर्हि तत्र मानसविचारः अपि भवति इति भेदः। अस्तु, तर्हि एवमेव वयं बहूनि शास्त्राणि योजयितुं शक्नुमः, अतः संस्कृतम् अध्येतव्यम् इति। अस्तु, किञ्चित् संस्कृतदिनविषये अपि वदामि इति मम मनसि आगतम्। किमर्थं संस्कृतदिनं रक्षाबन्धनम् इति कोऽपि जानाति वा? रक्षाबन्धनमेव किमर्थं संस्कृतदिनं? कोऽपि वदति? अत्र परीक्षा तु नास्ति निश्चयेन, मुक्ततया वदन्तु। कदाचित् मम ज्ञानवर्धनं भवेत्, अहम् एतत् कारणं न जानीयाम्। रक्षाबन्धनम् इत्येव किमर्थं संस्कृतदिनं, किमर्थं 15 ऑगस्ट् नास्ति, किमर्थं नागपञ्चमी नास्ति? अस्तु, तदर्थम् अस्माभिः किञ्चित् भारतीयपरम्परा ज्ञातव्या।
बहु पूर्वं यदा भारते गुरुकुलानि आसन् इत्युक्ते आङ्ग्लशासनात् पूर्वं वयं जानीमः 1830 वा 1831 ततः पूर्वं यदा सः लॉर्ड मेकॉले भारतम् आगतवान् तदा सः निरीक्षणं कृतवान् परीक्षणं कृतवान् भारते किं प्रचलति तर्हि सः लिखितवान् अस्ति यत् भारते सर्वत्र गुरुकुलानि सन्ति गुरुकुल पद्धतिः शिक्षणपद्धतिः अस्ति सः लिखितवान् अस्ति यत् गुरुकुले छात्राः संस्कृतमाध्यमेन एव पठन्ति विविधान् विषयान् पठन्ति न केवलं वेदमन्त्रान् अपि तु विज्ञानविषयान् अपि पठन्ति पुनः तत्र नीतिशिक्षणम् अहं भ्रष्टाचारं न करोमि अहं देशस्य कृते राष्ट्रस्य कृते मम ज्ञानस्य उपयोगं करोमि एतादृशं नैतिकं शिक्षणं भवति पुनः 100% तत्र साक्षरता अस्ति इति अपि सः लिखितवान् अस्ति तत् पत्रम् उपलब्धमस्ति लॉर्ड मेकॉले तर्हि सः लिखितवान् अग्रे यदि अस्माभिः अत्र शासनं करणीयं तर्हि किं करणीयम् एतेषां शिक्षणपद्धतिः नाशनीया वयम् अस्माकं शिक्षणं दद्मः ते विस्मरिष्यन्ति वयं किं स्मः इति तथैव अभवत् अग्रे तर्हि सा या पद्धतिः अस्ति गुरुकुलपद्धतिः तर्हि गुरुकुलपद्धतेः आरम्भः कदा भवति स्म सामान्यतः एकः संस्कारः भवति यथा अस्माकं विद्यालयस्य आरम्भः कदा तत् जून् तः भवति एवं 15 जून् इति निश्चितं भवति तथा पूर्व प्राचीनकाले गुरुकुले तत्र छात्रस्य एकं संस्कारः किमिति वेदोपाकर्म वा वेदोत्सर्जनम् यज्ञोपवीत संस्कारविधि इति वदन्ति यज्ञोपवीत जान्व इति तत् केवलं ब्राह्मणानां कृते न वस्तुतः सर्वे धारयन्ति स्म बालिकाः महिलाः अपि धारयन्ति स्म तर्हि सः संस्कारः गुरुकुले भवति स्म प्रायः 5 वर्षीयः 6 वर्षीयः 7 वर्षीयः सन् छात्रः गुरुकुलं गच्छति तत्र सः संस्कारः भवति इदानीम् अध्ययनस्य आरम्भः करणीयः तत् यज्ञोपवीतं धारणं कृत्वा व्रतबन्धः नियमानां पालनम् अग्रे शिक्षणं तर्हि शिक्षणं सुखार्थिनः कुतो विद्यार्थिनः सुखम् अतः विद्या प्राप्तव्या सुखानां त्यागः करणीयः एतदपि सुखमेव वस्तुतः तर्हि एवं पाठयति स्म तस्य आरम्भः रक्षाबन्धनदिने शिक्षणस्य आरम्भः रक्षाबन्धनदिने भवन्तः दिनदर्शिकायां पश्यन्तु गृहं गत्वा कैलेण्डर् भवति तत्र लिखितमस्ति नारायणी पूर्णिमा रक्षाबन्धन श्रावणी इति एवं लिखितमस्ति सः संस्कारः ततः शिक्षणस्य आरम्भः भवति पुनः सम्पूर्णं शिक्षणं संस्कृते तर्हि संस्कृतस्य गौरवं वयम् आदौ एव जानीमः ततः संस्कृतदिनम् इति आगतम् अस्तु तर्हि एतत् कारणम् अस्माकं स्मरणे भवतु अस्माकं सम्पूर्णं शिक्षणं गुरुकुलपद्धत्या संस्कृते एव आसीत् तत् गणितं भवतु इतिहासः भवतु सायन्स् विज्ञानं भवतु कोऽपि विषयः भवतु संस्कृते एव पठामः इति आसीत् अतः एतत् संस्कृतदिननिमित्तम् इदानीं कार्यक्रमः प्रचलति अतः अस्माभिः अवश्यम् एतत् ज्ञातव्यं पुनः ज्ञानं विज्ञानं साहित्यं कला इदानीं भगिन्यः सम्यक् नृत्यमपि कृतवत्यः तर्हि कलायाः भाषा अपि संस्कृतं सर्वम् आगतं साहित्यं तु अस्ति एव प्रसिद्धं ज्ञानं विज्ञानं तद्विषये वयम् उक्तवन्तः ज्ञानं नाम वेदाः पुराणानि उपनिषदः इति विज्ञानम् इदानीं बहूनि उदाहरणानि अहम् उक्तवान् तत्र फिजिक्स् भवतु केमिस्ट्री भवतु एतत् सर्वं कलाविषये तु बहवः ग्रन्थाः सन्ति नाट्यशास्त्रमपि अस्ति पुनः साहित्यं तर्हि एवं बहुषु विषयेषु संस्कृतस्य प्रसारः अस्ति एव अतः अस्माभिः तत् पठनीयम् इतोपि गुरुकुले पञ्चविद्याः पाठ्यन्ते स्म इति मया CBSE पुस्तकात् स्वीकृतम् एतत् पञ्चविद्याः तत्र यदा छात्रः तत्र गुरुकुलं गच्छति तदा एकं तु शब्दविद्या शिल्पविद्या आयुर्वेदः हेतुविद्या आध्यात्मिकी विद्या पञ्चाङ्गी शिक्षणं शब्दविद्या व्याकरणम् इदानीं भवन्तः
पाणिनीयं व्याकरणं पठन्ति सूत्राणि अपि पठन्ति तर्हि तत् ज्ञानं नाम शब्दविद्या शब्दः कथं निर्मीयते इ उल् ऋ लृ इत्यादिकं भवन्तः पठितवन्तः स्युः। पुनः व्याकरणेन किं भवति एकं तु अस्माकं स्मरणशक्तिवर्धनमपि भवति ग्रहणशक्तिः अपि वर्धते तादृशमस्ति पाणिनीयं व्याकरणं निर्दुष्टम्। अतः शब्दविद्या अनन्तरं शिल्पविद्या तत्र शिल्पानि यन्त्र ज्योतिष एतत् सर्वं शिल्पविद्यायां भवति। आयुर्वेदः तद्विषये मम तु अधिकारः नास्ति अत्र वक्तुं भवन्तः आयुर्वेद सर्वे तज्ञाः तर्हि आयुर्वेदः आयुषः वेदः पुनः तत्र हेतुविद्या इति एकः विषयः तत्र न्याय दर्शनं तर्कशास्त्रं षट् शास्त्राणि सन्ति तत्र न्यायशास्त्रं गौतमस्य इति अस्ति वैशेषिकदर्शनं द्वयोः मिलित्वा तर्कसंग्रहः दृष्टिः जीवनदृष्टिः लभ्यते। अतः हेतुविद्या अहं किमर्थं जीवामि सृष्ट्यां ये पदार्थाः सन्ति ते कथं निर्मिताः भवन्ति एतत् सर्वं तत्र न्यायदर्शन तर्कसंग्रहमध्ये अस्ति। अन्तिम विद्या आध्यात्मिकी विद्या जीवनदर्शन रहस्यानि इत्युक्ते उपनिषदः जीवनस्य दर्शनम् अहं किमर्थं जीवामि केवलं तत्र आहारनिद्रा भयमैथुनं च वा न मनुष्यस्य जन्म मोक्षप्राप्त्यर्थम् अस्ति। अन्येषु सर्वेषु जीवेषु एतादृशी शक्तिः चिन्तनशक्तिः नास्ति मोक्षप्राप्तये। अतः तत् परमात्मा जीवात्मा इत्यादिकं यत् मोक्षज्ञानम् आत्मज्ञानम् अस्ति तत् प्राप्तुं मनुष्यस्य एव योग्यता। अतः सा आध्यात्मिकी विद्या अध्यात्म आत्मनः विषये आत्मनि इति एवं भवति। अतः एवं पञ्चविद्याः गुरुकुले पाठ्यन्ते स्म। वयं किञ्चित् एतेन माध्यमेन अस्माकं विषयः किमस्ति वयम् आयुर्वेदं तु पठामः परम् आयुर्वेदस्य भाषा या संस्कृतम् अस्ति सा भाषा तस्याः फ्लेवर्स् आफ् संस्कृति इति दर्शयन् अस्मि अहं विविधाः तस्य किं वदामः विविधाः प्रकाराः इति एवं वक्तुं शक्यते। अस्तु तर्हि इदानीम् एवं निश्चितं यत् संस्कृतभाषा मया निश्चयेन अध्येतव्या न केवलम् आयुर्वेदे अपि तु विविधासु शाखासु संस्कृतं कथम् अस्ति इति कथं भवति प्रत्येकं ग्रन्थस्य शैली भवति। यथा आयुर्वेदस्य भाषा संस्कृतं किञ्चित् तत् सुश्रुतसंहिता भाषा किञ्चित् कठिना परं भवन्तः भगवद्गीतां पठन्तु अतीव सरलं कर्मण्येवाधिकारस्ते मा फलेषु कदाचन अथवा धृतराष्ट्रवाच धर्मक्षेत्रे कुरुक्षेत्रे अतीव सरलं यः संस्कृतं न जानाति सः अपि अर्थम् अवगच्छति। अतः गीतायाः भाषा सरला अस्ति रामायणस्य भाषा अपि सरला अस्ति महाभारतस्य भाषा संस्कृतम् एवं प्रत्येकं ग्रन्थस्य काचित् शैली भवति वर्तनी भवति। तर्हि तथा आयुर्वेदस्य अपि काचित् शैली अस्ति सा शैली अस्माभिः ज्ञातव्या। प्रायशः एवं भवति पश्यन्तु अन्यभाषासु यत् पुस्तकम् अस्ति तत् वयम् अनुवादरूपेण पठामः तर्हि तावान् आनन्दः न भवति। अहं तु मराठी अस्मि अतः पु ल देशपाण्डे वपुकाळे तस्य उदाहरणानि वदामि निश्चयेन। पु ल देशपाण्डे तत् अन्तु वर्मा भवतु महिस् भवतु कथा मुम्बैकर पुणेकर नागपूरकर भवन्तः तस्य अनुवादं पठन्तु नास्ति तथा परं तावान् आनन्दः नास्ति। यदा वयम् अन्यभाषायां तत् पठामः सः आनन्दः न लभ्यते कारणं तत्र मातृभाषायाः स्पर्शः अस्ति। पु ल देशपाण्डे मराठी भाषायां लिखितवान् अस्ति तस्यामेव भाषायां तस्य आनन्दः भवति। आङ्ग्लभाषायामपि तथैव हैरी पाटर् भवतु अस्ति खलु वयं मराठीमध्ये पठामः परं तथा आनन्दः नास्ति। किमर्थं भाषायाः काचित् वैशिष्ट्यं वर्तनी भवति। तथैव अत्र अपि आयुर्वेदविषये अपि वयं ट्रान्स्लेशन् अनुवादस्य अपेक्षया यावत् शक्यम् आदौ संस्कृतं पठित्वा व्याकरणं ज्ञात्वा साक्षात् टेक्स्ट् यत् संहिता अस्ति तथा एव किमर्थं न अवगन्तुं शक्नुमः। इदानीम् अहं संस्कृतं वदामि स्पष्टमस्ति खलु शब्दाः स्पष्टाः खलु
नाम कठिनं तु नास्ति इति मन्ये। कदाचित् मध्ये मुखारि पश्यामि अहं स्पष्टं भवति वा इति। तर्हि कथम् एतस्य अभ्यासः कुतः आरम्भः भवतु भाषाशिक्षणस्य? इदानीं निश्चितम् आयुर्वेदः पठनीयः, संस्कृतभाषया एव पठनीयः। तदर्थम् इदानीं व्याकरणस्य विषये तु प्राध्यापकाः पाठयन्ति एव प्रथमवर्षतः, संज्ञा परिभाषा सूत्राणि। तथापि कथं भवति भाषाशिक्षणं, कस्याः अपि भाषायाः शिक्षणस्य आरम्भः कथं कदा भवति जानन्ति वा? यः बालः अस्ति सः आदौ किं व्याकरणं पठति वा, वर्णमालां पठति वा, अ आ इ ई एवं किमपि पठति वा? बालः नाम शिशुः इति चिन्तयन्तु। सः यदा प्रथमं शब्दं भाषते तदा किं सः पूर्वं व्याकरणं पठितवान् अस्ति? न। तर्हि सः कथं वदति? श्रवणं किं करोति? सर्वं प्रथमं श्रवणम्। एकः भाषाशास्त्रज्ञः वदति यत् सामान्यतः शिशुः 1,44,000 1,44,000 इति एतावन्ति वाक्यानि यदा सः शृणोति तदा तस्य मुखात् प्रथमः शब्दः आगच्छति। भाषाशास्त्रज्ञस्य मतं। संख्या अग्रे पृष्ठे भवेत् किञ्चित्। तर्हि मम कथनस्य आशयः, सः बालः अपि मातृभाषाशब्दः यदा तावत् श्रवणं करोति तदा प्रथमं शब्दं वक्तुं शक्नोति। तर्हि अस्माभिः संस्कृतं पठितुं कियत् श्रावणं करणीयं, श्रवणाभ्यासः करणीयः। सत्यं किल? वयं संस्कृतं पठितुम् इच्छामः, श्रवणेनैव आरम्भः, साक्षात् पठनस्य आरम्भः न तथा। तर्हि श्रवणं करणीयम्। आदौ श्रवणम्, अनन्तरं भाषणं। यथा बालः करोति, सः बहून् शब्दान् शृणोति, अनन्तरम् एकैकं वाक्यं बाबा मामा काका एवं किमपि लघु लघु वाक्यानि रचयति, फलं पाणि दे एवं किमपि। तर्हि भाषणस्य अभ्यासः, अनन्तरं पठनं भवति। किं करोति सः? यदा तत् पुस्तकम् आगच्छति, इदानीं तु लेखनस्य अभ्यासः विद्यालये, परं पूर्वं मम समये तथा न आसीत्। वयं साक्षात् अक्षर ओळख क ख ग घ एवं पठनम्, अन्ते लेखनं भवति स्म। इदानीं पश्यन्तु अस्माकं शिक्षणपद्धतिः कथम् अस्ति? साक्षात् विपरीतम्। आरम्भे एव लेखनं कारयन्ति। अतः भाषायाः अभ्यासस्य वा अवगमनस्य कश्चन क्रमः भवति। 4 सोपानानि। एकवारं वदन्तु। श्रवणं, भाषणं, पठनं, लेखनं। 4 सोपानानि। मध्ये उल्लङ्घ्य न गन्तव्यम्। एकं सोपानम् उल्लङ्घ्य न गन्तव्यम्। श्रवणं, भाषणं, पठनं, लेखनं। तर्हि एतदर्थम् अस्माभिः किं किं श्रवणं करणीयम् इति अवश्यं चिन्तनीयं। संस्कृते श्रवणम्, इदानीम् अस्माकं हस्ते तत् अस्ति चलभाषीयन्त्रं, तत्र तु बहु किमपि श्रोतुं शक्नुमः। अत्र आरम्भे अपि अनिल कुंबळे तस्य वीडियो क्लिप् आसीत्। संस्कृतदिननिमित्तं बहवः प्रतिष्ठिताः पैट् एवं किमपि सूचितवन्तः, शुभाशयान् दत्तवन्तः। तर्हि एकं तु तत् श्रवणं शक्यते। अहं श्रवणस्य उपायान् कांश्चन वदामि, भवन्तः लेखितुं शक्नुवन्ति कथं श्रवणाभ्यासः करणीयः। एकं तु संस्कृते श्रवणं नाम साक्षात् प्राध्यापकस्य मुखात् भवति। अहं जानामि महोदयः संस्कृते एव पाठयति इति। तर्हि प्रत्यक्षं श्रवणम्। इदानीं छात्राः परस्परं मिलन्ति। यथा अत्र प्रस्तुतीकरणम् अभवत्, सः नारायणः आगतवान्, ओहो किमस्ति इति भगिनी उक्तवती, सुन्दरमिति। परस्परम् अनौपचारिकः अपि, एतत् तु औपचारिकम् आसीत्, अनौपचारिकः वार्तालापः संस्कृतेन भवतु, वदामः किञ्चित् संस्कृतेन, एवं शक्यते। द्वितीयं, संस्कृते वार्ताः। प्रतिदिनं आकाशवाण्यां रेडियो मध्ये 5 निमेषात्मिकाः वार्ताः भवन्ति। 5:45 तः 7:00 6:55 to 7। तत् वयं श्रोतुं शक्नुमः। वार्तावली इति कार्यक्रमः भवति, तस्यापि इदानीम् अत्र आसीत्।
शनिवासरे रविवासरे डीडी न्यूज मध्ये संस्कृतवार्ताः वार्तावली अर्धघण्टा कार्यक्रमः भवति। संस्कृतगीतानि साक्षात्कारः एवम् अतीव मनोरञ्जकः कार्यक्रमः भवति। तत् वयं श्रोतुं शक्नुमः। इदानीं तु चलभाषे बहु किमपि तत्र किं बालानां गीतानि वा संवादाः एप्स् सन्ति तन्त्रांशः। तर्हि वयं निश्चयं कुर्मः प्रतिदिनम् अहं 10 निमेषान् यावत् 10 मिनिट्स् संस्कृतं शृणोमि श्रवणाभ्यासं करोमि एवं निश्चयं कुर्मः। तर्हि निश्चयेन श्रवणस्य अभ्यासः भवति चेत् भाषणार्थं शब्दाः स्फुरन्ति। भाषणार्थं शब्दः आवश्यकः खलु, अतः आदौ पूरणीयं भाषणं यथा उक्तवान् परस्परं संवादः शक्यते। भाषणं यथा इदानीम् एषः कार्यक्रमः अभवत्, प्रतिमासं किञ्चित् लघु कार्यक्रमः शक्यते सम्भाषणं, यत् केवलं तत् इन्द्रपुरीन उद्यानमेलनं द्वे भगिन्यौ उद्याने मिलतः तर्हि कथं वार्तालापः अथवा वर्गः प्रचलति। भवत्याः गृहपाठः अभवत् वा, आचार्यः गृहपाठं दत्तवान्, भवती लिखितवती वा, एतादृश लघु लघु संवादाः यदा भवन्ति तदा अस्माकम् आत्मविश्वासः वर्धते। क्रीडाः शक्यन्ते, संस्कृते क्रीडाः 1 2 3 4 5 6 एतद्विषये। एवं भाषणार्थं विविधाः उपायाः चिन्तनीयाः। श्रवणं, भाषणं, पठनम्। इदानीं तृतीय स्तरे पठनं तु तद्ग्रन्थे तु अस्ति एव, तद् अवश्यं पठामः, परं तेन सह शब्दसङ्ग्रहवर्धनार्थम् अनेके ग्रन्थाः सन्ति, पुस्तकानि सन्ति। संस्कृतभारत्याः बहूनि कथापुस्तकानि, कोशपुस्तकानि सन्ति। तर्हि पञ्चतन्त्रकथा लघुपुस्तकम् अस्ति। सामान्यतः एवं दिनद्वये वयं पूर्णं कर्तुं शक्नुमः तादृशं लघुपुस्तकं पञ्चतन्त्रकथाः। अथवा एतदेकं संस्कृतभारत्याः प्रकल्पः अस्ति सम्भाषणसन्देशः। जानन्ति वा, कोऽपि जानाति एतद्विषये? तर्हि एतत् अत्यन्तं सुन्दरं मासिकं सम्भाषणसन्देशः, बेङ्गलूरुतः प्रकाशनं भवति। आबालवृद्धानां कृते अस्ति, इत्युक्ते अत्र बालानां कृते कथाः, बालमोदिनी इति कश्चन विभागः, लघु कथाः सन्ति। पुनः तत्र कुतुककुटी इति एकः विषयः अस्ति, इत्युक्ते कोड पजल् सदृशं किमपि भवति। पुनः केचन वैज्ञानिकाः लेखाः भवन्ति, ये संस्कृते विशेषं विज्ञानं ज्ञातुम् इच्छन्ति तेषां कृते। काचित् धारावाहिनी कादम्बरी सदृशं भवति, विदेशीयवार्ताः भवन्ति। एवम् अत्यन्तं सरलभाषया लिखितं। भवन्तः निश्चयेन पठित्वा ज्ञातुं शक्नुवन्ति। सरलभाषया लिखितमस्ति। एतेन अस्माकं शब्दसङ्ग्रहः वर्धते। कदाचित् आयुर्वेदे विषये अपि लेखः भवति। अहं पठितवान्, अहं न स्मरामि, कदाचित् गतमासस्य मासिके एतत् सञ्जीवनी अस्ति खलु, सञ्जीवनी, हनुमान्, लङ्का, तर्हि सा सञ्जीवनी वनस्पतिः का, एतद्विषये लेखः अस्ति। कुत्र प्राप्यते, द्रोणागिरि वा इत्युक्ते किं, तद्विषये तादृश्यः चतस्रः वनस्पतयः सन्ति इति सञ्जीवनी सदृश्यः एतादृशलेखाः अपि भवन्ति। तर्हि एतादृशम् एतत् मासिकम्, एतस्य वार्षिकं मूल्यं 200 रूप्यकाणि केवलं, वार्षिकं 200। अत्यन्तं वर्णयुक्तम् अस्ति, उत्तमः कागदः अस्ति, पुनः ज्ञानमपि अस्ति। पुनः एतस्य वैशिष्ट्यमस्य ई कॉपी अपि उपलब्धा अस्ति। पुनः भारते प्रप्रथमम् ऑडियो मैगजीन् अस्ति एतत्। भारते प्रप्रथमं वेरी फर्स्ट ऑडियो मैगजीन्, इत्युक्ते भवन्तः अन्तर्जाले समानसमये तत् पठितुं श्रोतुमपि शक्नुवन्ति। तत्र प्रत्येकं लेखस्य कृते ऑडियो अपि भवति, ऑडियो मैगजीन्। अवश्यं पश्यन्तु, एतस्य उपयोगः कर्तुं शक्यः। सम्भाषणसन्देश.in इति सैट् अस्ति, तस्य पठनेन अस्माकं शब्दसङ्ग्रहः वर्धते। तृतीयः उपायः अस्माकं भाषा कौशलवर्धनार्थम्। अहम् आयुर्वेदेन सहैव योजयन् अस्मि सर्वं। भवन्तः आयुर्वेदछात्राः, प्रतिदिनं संस्कृतेन सम्बन्धः अस्ति एव, तर्हि
किं किं करणीयं मया इतोपि मम संस्कृत भाषण कौशलं तथा च भाषा विकासः साधनीयः। तदर्थं किं करणीयं? श्रवणं करणीयं, द्वितीयं भाषणं, परस्परं वार्तालापः, पठनम्, अन्तिमः विषयः अस्ति लेखनं। लेखनविषये तु मम अपेक्षया प्राध्यापकः कारयति एव। लेखनं तत् किं लेखः भवति असैन्मेण्ट् तद् भिन्नं। वयं स्वयं लिखामः किञ्चित्। आयुर्वेदः, मम जीवने आयुर्वेदस्य महत्त्वम् अहम् आग्रहं करोमि, एतादृशी निबन्धस्पर्धा भवतु अग्रिमवर्षे छात्राणां कृते, यत् आयुर्वेदेन मम जीवने परिवर्तनं संस्कृते लिखामः। भारतस्य गौरवं संस्कृतम् एतद्विषये लिखन्तु। किञ्चित् निबन्धस्पर्धा भवति चेत् वयं स्वयं लिखामः, तेन लेखनाभ्यासः भवति। अस्तु, तर्हि एवं 4 सोपानानि मया उक्तानि। इतोपि संस्कृतं किमर्थं तथा बहु किमपि वक्तुं शक्यते, परं टिप्पणीरूपेण लिखितमस्ति, अतः वदामि यत् ज्ञानविज्ञानभाषा अस्ति इति सत्यमेव संस्कृतं, परम् इदानीं सम्पूर्णे विश्वे संस्कृतं प्रति महान् आदरः अस्ति। पश्यन्तु, भारतस्य तथा एतादृशी अन्या भाषा नास्ति यत्र सर्वेषु राज्येषु सम्मानः आदरः अस्ति। उदाहरणार्थं हिंदी भाषा, तत्र केरळ वा तत्र तमिळ्नाडु तेन वदन्ति स्वयं, तत्र तावान् आदरः नास्ति, परं संस्कृतं प्रति सर्वत्र आदरः अस्ति। तस्य कारणं किम्? अस्माकं पूर्वसूरिणः तत्र काश्मीर मध्ये सः बिल्हण कल्हण एते कवयः संस्कृतकवयः जाताः। पुनः तत्र महाराष्ट्रे तु श्रीभा वर्णेकर एतादृशः संस्कृतकवयः, केरळ मध्ये शङ्कराचार्यः, इत्युक्ते भारते सर्वत्र वयं पश्यामः तादृशः विद्वांसः पण्डिताः अभवन् ये संस्कृते रचनां कृतवन्तः। साहित्यं भवतु, कला भवतु, विज्ञानं भवतु। अतः भारतस्य एकात्मतायाः भाषा संस्कृतम् इति वयं वक्तुं शक्नुमः। कुत्रापि वयं गच्छामः, संस्कृते कश्चन ग्रन्थः अपि दृश्यते, आदरः अपि वर्तते जनेषु, अतः संस्कृतम् आवश्यकम्। पुनः एकं तत्र विश्वे याः समस्याः सन्ति, बह्व्यः समस्याः, प्रामुख्येन तिस्रः समस्याः सद्यः काले। एकं तु प्रदूषणं, भ्रष्टाचारः, तथा च आतङ्कवादः इति। एवं किञ्चित् वर्गीकरणं कुर्मः चेत् तिस्रः समस्याः: प्रदूषणं, भ्रष्टाचारः, तथा च आतङ्कवादः। तर्हि तिसॄणाम् अपि समस्यानां निवारणार्थं संस्कृतम् उपयुक्तम् अस्ति इति मम मतं, न वैज्ञानिकानां मतं। चिन्तयन्तु, प्रदूषणं, वनस्पतिविज्ञानम्, आयुर्वेदं, वनस्पतिरक्षणं, तेन माध्यमेन प्रदूषणं न भविष्यति, तद्विषये ग्रन्थाः सन्ति। भ्रष्टाचारविषये किं वक्तव्यं? नीतिशतकं, भर्तृहरिः तस्य काव्यानि, पञ्चतन्त्रकथाः, हितोपदेशः। वस्तुतः सर्वेषु ग्रन्थेषु नीतिः, किं वदन्ति, वेल्यू एजुकेशन् इति वदामः चेत् भारः भवतु। तर्हि सद्यः तस्य महत्त्वं वर्धते। आचारः किमर्थं भ्रष्टः भवति? नीतिः नास्ति। इदानीं तदेव अस्माकं नूतन शिक्षा एतत् किं रिपि मध्ये तदागतमपि अस्ति। अतः संस्कृतं किमर्थं? भ्रष्टाचारः मास्तु। भ्रष्टाचारः केवलं धनेन न भवति। अहं कक्षायां विलम्बेन आगच्छामि, सः भ्रष्टाचारः। चायपानार्थं गच्छामि, भ्रष्टाचारः। तर्हि तथा चिन्तनं न भवेत् इति कृत्वा संस्कृतम् आवश्यकम्। आतङ्कवादविषये तु किं वदामः? वस्तुतः मनुष्यः यदा नीतिशिक्षणं प्राप्नोति, तस्य आचरणं शुद्धं भवति, तर्हि निश्चयेन सः समाजदूषणं न करोति। पुनः अस्माकं संस्कृतिः पश्यन्तु, वयं केवलं भारतम् इति न वदामः। परदेशः शब्दः नास्ति, अस्माकं विदेशः इति शब्दः अस्ति।
संस्कृते परदेशः न विदेश विशिष्टः देशः विदेशः वसुधैव कुटुम्बकम् अयं निजं परो वेति गणना लघुचेतसा वसुधैव कुटुम्बकं कृण्वन्तो विश्वमार्यम् एतादृशानि वाक्यानि किं दर्शयन्ति सम्पूर्णं विश्वम् अस्माकं कुटुम्बम् अतः यः संस्कृतं पठति सः कदापि अन्येषां किं पीडार्थं न चिन्तयति आतङ्कवादमाध्यमेन आगतम् तिस्रः समस्याः प्रदूषणं भ्रष्टाचारः आतङ्कवादः त्रयाणां तिसॄणां समस्यानां निवारणं संस्कृते अस्ति अतः संस्कृतं पठनीयम् आयुर्वेद छात्राः भवन्तः अतः एतेन माध्यमेन कथं भवति रुग्णानां वा सर्वस्य मानवस्य अस्माकं सम्पर्कः भवति कारणं प्रत्येकः मनुष्यः स्वशरीरविषये जागरूकः भवति अतः वैद्यविषये तस्य इतोपि स्नेहभावः भवति एव तस्य कृते देवः साक्षात् सत्यं खलु रुग्णस्य कृते वैद्यः तु देवतुल्यः एव भवति तर्हि अस्माभिः एतेन माध्यमेन किञ्चित् संस्कृतपठनार्थं प्रेरणा दीयते तर्हि तस्यापि जीवनस्य कल्याणं भवति पूर्वं भारते शिक्षणं पुनः औषधं तथा च धर्मज्ञानम् एतस्य विक्रयणं न भवति स्म जानन्ति खलु शिक्षणं नाम ये शिक्षकाः आसन् ते स्वयं धनं न स्वीकुर्वन्ति स्म ग्रामः तेषाम् उदरं पूर्णं करोति स्म वैद्याः अपि तथैव धर्मः नाम धर्मविषयकाः पुरोहिताः अर्चकाः प्रवचनकाराः कीर्तनकाराः एते अपि धनं न स्वीकुर्वन्ति स्म समाजः तेषाम् उदरनिर्वहणं करोति स्म तर्हि तद्दृष्ट्या वयमपि भवतु इदानीं कालः परिवृत्तः वयं धनं स्वीकुर्मः तथापि मनसि भावः एवं भवेत् अहम् आयुर्वेदवैद्यः अस्मि अहं धनं स्वीकरोमि तथापि तस्य आचरणं शुद्धं भवेत् इति मया द्रष्टव्यं शरीरं तु स्वस्थं भवेदेव परं तस्य मनसः अपि आरोग्यं मया चिन्तनीयम् एतादृशं चिन्तनं करणीयम् अस्तु सर्वेषां मुखानि दृष्ट्वा अन्तिमघट्टे आगच्छामि अहम् एकां कथां वदामि वस्तुतः कथायाः माध्यमेन एकं तु मनोरञ्जनमपि भवति बोधः अपि भवति पूर्वं श्रुता स्यात् कदाचित् एकः ग्रामः आसीत् सावधानं शृण्वन्तु आयुर्वेददृष्ट्या महत्त्वपूर्णः अतः वदामि तस्मिन् ग्रामे एकः धनिकः धनवान् मनुष्यः बहु किमपि सम्पत्तिः गाडी बंगला इत्यादिकं यानानि सन्ति परं सर्वदा रुग्णः भवति स्म कारणं किं सर्वदा व्यस्तः कार्ये व्यायामः नास्ति भोजनविषये अपि अनास्था अतः रुग्णः भवति स्म प्रतिमासं वैद्यं गच्छति स्म वैद्यः किमपि औषधं वदति तथापि एतस्य जीवनपद्धतिः योग्या न अतः पुनः रुग्णः भवति स्म एवं बहु त्रस्तः सः एकदा सः एकस्य वैद्यस्य विषये श्रुतवान् अनन्तभट्टः इति त्या वैद्यस्य नाम एकस्मिन् लघुग्रामे सः वसति स्म तर्हि एषः धनिकः तस्य विषये श्रुतवान् सः अतीव प्रसिद्धः यः रुग्णः तत्र गच्छति सः स्वस्थः भवति एव अस्तु तर्हि एषः धनिकः सः सेवकं प्रेषितवान् तत्र वैद्यं वदतु मम चिकित्सा कर्तव्या आगच्छतु इति सेवकः तत्र गतवान् सः अनन्तभट्टः वैद्यः उक्तवान् यत् अस्तु अहं चिकित्साम् अवश्यं करोमि परं मम इच्छा अस्ति यः रुग्णः चिकित्साम् इच्छति सः स्वयं मम समीपे आगच्छेत् पुनः सूर्योदयात् पूर्वं चलित्वा आगच्छेत् इति मम इच्छा अस्ति एषः धनिकः अरे बापरे एवं वा परम् इदानीं किं करणीयं स्वस्थः भवितुम् इच्छामि अस्तु सः प्रभाते शीघ्रम् उत्थाय तत्र गतवान् चलित्वा गतवान् प्रभातकालः सुरम्यः पुनः ग्रामपरिसरः यथा अत्र आसीत् वृक्षाः सन्ति निर्झराः वहन्ति
सुन्दरं वातावरणं किञ्चित् प्रसन्नः वैद्यं प्रति गतवान् अनन्तभट्टः। तर्हि अनन्तभट्टः उक्तवान्, महोदय अत्र समीपे एका नदी अस्ति, भवान् प्रातःकाले करणीयानि कार्याणि समाप्य नद्यां स्नानं कृत्वा अत्र आगच्छतु, अनन्तरम् अहम् उपायं वदामि, चिकित्सां करोमि। एषः धनिकः, अरे किं भो, एषः भो अन्यदेव किमपि वदति, परं करणीयम्, अतः अस्तु तथा चलित्वा गच्छति। नद्याः समीपं गत्वा प्रातःकालीनं सर्वं समाप्य नद्याः जले स्नानं करोति, किञ्चित् फ्रेश् भवति सः, आगच्छति पुनः। यदा सः आगच्छति तदा वैद्यः वदति, मम पत्न्या अल्पाहारः प्रातराशः कृतः अस्ति, भवान् किञ्चित् सात्विकम् आहारं भुनक्तु। भुनक्तु योग्यं वा न, किं भवति, भुञ्जाता इति, तत्र भुनक्ति इति भिन्नः अर्थः भवति, खादतु, सरलं संस्कृतं। तर्हि प्रातराशं करोतु, अस्तु। तर्हि सः धनिकः तत्र उपविश्य, इदानीं किञ्चित् फ्रेश् आसीत्, अतः सम्यक् प्रातराशं कृतवान्, वा आनन्दः। मध्याह्नसमयः, तत्र उद्यानम् आसीत् एकम्, उद्याने एव दोला आसीत्, दोला जानन्ति खलु, झूला। तर्हि सः दोलायाम् उपविशति, वैद्यं वदति, महोदय मम रोगस्य उपायं वदतु। तर्हि अनन्तभट्टः वैद्यः, एवमेव, एवं रोगाः भवन्ति, रोगाणाम् एते प्रकाराः भवन्ति, एवं किमपि जल्पनं करोति। सः धनिकः निद्राति, तत्र दोलायाम् उपविष्टः, एवमेव सुखदः वायुः निद्रां करोति, मध्ये एव जागृतः भवति, ओहो क्षम्यतां महोदय, अहं निद्रां कृतवान्, भवान् उपायम् उक्तवान् वा? तर्हि वैद्यः उक्तवान्, अहम् उपायं न उक्तवान्, साक्षात् आरम्भं कृतवान् उपायस्य, भवतः उपचाराः आरब्धाः सन्ति। भवान् यदा अत्र आगतवान् तदा एव भवतः उपचाराः आरब्धाः। मम सहायकाः 6 वैद्याः सन्ति, ते भवतः उपचारान् आरब्धवन्तः। एषः पश्यति, समीपे कोऽपि वैद्यः नास्ति, कथं 6 वैद्याः? तर्हि वदामि, ते अमूल्याः 6 वैद्याः के? एकं तु प्रातःकाले भवान् चलित्वा आगतवान्, व्यायामः इति एकः वैद्यः। सुखदवायुः नद्याः समीपे, एषः सुखदः नास्ति, तर्हि सुखदवायुः इति नद्याः जले शीतलजलं स्नानं तृतीयं। पुनः भवान् तत्र प्रातराशं सात्विकम् आहारं स्वीकृतवान्, सः एकः। पुनः तत्र प्रातःकाले भ्रमणम् अभवत्, चलनम् अभवत्, सोऽपि एकः उपायः। अन्तिमः उपायः विश्रामः। भवान् केवलं दोलायाम् उपविश्य एवमेव निद्रां कृतवान्, सुखदनिद्रा, तदर्थं गुलिकां न खादितवान्। तर्हि एते 6 वैद्याः, सूर्यप्रकाशः, सुखदवायुः, शीतलजलं, सात्विकः आहारः, विश्रान्तिः, व्यायामः, एते 6 वैद्याः यदि भवतः सहायार्थं भवन्ति तर्हि मम आवश्यकता एव नास्ति। एते एव अनर्घाः 6 वैद्याः सन्ति। यदि 7मस्य वैद्यस्य आवश्यकता अस्ति तर्हि अहम् अस्मि। तर्हि एतादृशी कथा वयम् अवश्यम् इतः बोधं प्राप्नुमः। किं शरीरस्य चिकित्सां कुर्मः वा? तद् भवतु, परम् आचरणम् इदानीम् आयुर्वेदे तु अस्ति एव खलु, दिनचर्या कथं भवेत्, दिनचर्या इति। अतः सा दिनचर्या महत्त्वपूर्णा। इदानीन्तनकाले तद् न भवति, अतः वयं तदर्थम् अवश्यं प्रयत्नं कुर्मः। अस्तु, तर्हि पुनश्च एकवारं सर्वेभ्यः संस्कृतदिनस्य किं शुभाशयान् दत्वा भवतां सर्वेषाम् अग्रे आयुर्वेदे पठनार्थं न, भारतस्य कृते, राष्ट्रस्य कृते योगदानार्थं शुभाशयान् उक्त्वा अहम् अत्र विरमामि। धन्यवादः। योगेन चित्तस्य पदेन वाचा मलं शरीरस्य च वैद्यकेन योपकारोत्तम प्रवरं मुनीनां पतञ्जलिं प्राञ्जलिरानतोऽस्मि।
Before proposing vote of thanks, I would request our Dean Sir and a speaker, Mr. Vikrant Joshi Sir, to please come up on stage to felicitate our ready-to-be students who have secured highest marks in Sanskrit subject in university examinations in the senior batches. Uh, 20, 23 and 22 batch, Tulsi Soni and Roshni Patil. I think Tulsi Soni is absent. Miss Roshni Patil. Twenty, 23 and 24 batch, Padmaja Mauri. Miss Padmaja Mauri and Miss Harshita Alsi. For next year, why should girls have all the fun? So boys, please. Thank you. Harshita Alsi. श्री चरकाचार्याय नमो नमः, श्री धन्वन्तरे नमः, सर्वेभ्यः नमो नमः। अल्पानामपि वस्तूनां संवति कार्यसाधिका ऋणय गुणत्वमापन्नैः बध्यन्ते मत्तदन्तिनः। The greatest of the tasks can be done by organizing the small things. There is never-ending list of individuals who have contributed directly and indirectly to this program and they deserve praise for the same. अस्माकं भारतीय संस्कृतिः तु कृतज्ञतां पाठयति। कृतज्ञता नाम कार्ये साहाय्यं कुर्वतः प्रति आभार प्रकटनम्। अनेन विना कस्यापि कार्यक्रमस्य पूर्तिः न भवति। अतः यद्य ये प्रत्यक्ष अप्रत्यक्ष रूपेण साहाय्यं कृतवन्तः तेभ्यो सर्वेभ्यो सविनयं धन्यवादां व्याहृत्य समापयामि वयम्। I convey my deep regards and hearty thanks to Honorable Dr. D.Y. Patil Sir, Founder President D.Y. Patil University. I convey my regards and thanks to Honorable Dr. Vijay Patil Sir, President and Chancellor D.Y. Patil Deemed to be University for his exceptional guidance and support in organizing every event. I convey my regards and hearty thanks to respected Dr. Shivani Patil Madam, Vice President and Pro-Chancellor of D.Y. Patil Deemed to be University for her great support and encouragement. I heartily thank to respected Dr. Vandana Mishra Madam, Vice Chancellor D.Y. Patil University. We are thankful to our Dean and Head of the Department, respected Dr. Mahesh Kumar Parikh Sir. This arrangement would have not been possible without his support. Thank you sir. We are thankful to Dr. Rakesh Somani Sir, Dean, School of Pharmacy, D.Y. Patil Deemed to be University for gracing the event. We are grateful to our great guest speaker, Mr. Vikrant Joshi Sir, for his thought-provoking lecture to our students as well as faculty. Dhanyavad Mahodaya. On behalf of our department, I say big thanks to all first-year students for mind-blowing performances and their active participation in the program. Thanks a lot. We are thankful to all teaching faculty, students, hospitality team, my colleagues, IT support team, and in short, I would describe today's program as Yadi Hasti Tadanyatra Yanye Hastina Tatkwachit. Thank you. Om Sarve Bhavantu Sukhinah, Sarve Santu Niramayah, Sarve Bhadrani Pashyantu, Ma Kaschit Dukkha Bhag Bhave. Om Shanti, Shanti, Shanti.